हरि बोला हरि बोला हरि बोला योगिनश्चैव पश्यन्तात्मानवस्थितं शक्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः गदादित्वं गतं तेजो जगदभासयतेऽखिलो गच्छं रामसि यच्चाग्नो तत्तेजो विद्धिमामगो कामाविश्वच भूतानि धारयादहमोजसा कृष्णामीचौषधी सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधः सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेव चाह द्वावैमो पुरुषो